शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते षष्ठस्कन्धे पञ्चमोऽध्यायः। श्रीशुक उवाच तस्यां स पाञ्चजन्यां वै विष्णुमाया उपबृंहितः हर्यश्व संज्ञान् अयुतं पुत्रान् अजनयद् विभुः अपृथग् धर्मशीलाः ते सर्वे दाक्षायणा नृप पित्रा प्रोक्ताः प्रजासर्गे प्रतीचीं प्रययुः दिशं तत्र नारायणसरः तीर्थं सिन्धुसमुद्रयोः सङ्गमः यत्र सुमहत् मुनिसिद्धनिषेवितं तद् उपस्पर्शनाद् एव विनिर्धूतमल आशयाः धर्मे पारमहंस्ये च प्रोत्पन्नमतयः अपि उत तेऽपि रेत्तप एव उग्रं पितृ आदेशेन यन्त्रिताः प्रजा विवृद्धये यत्तान् देवर्षिः तान् ददर्शः उवाच च अथ हर्यश्वाः कथं स्रक्ष्यथ वै प्रजाः अदृष्ट्वा अन्तं भुवः यूयं बालिशा बत पालकाः तथा एकपुरुषं राष्ट्रं बिलं च अदृष्टनिर्गमं बहुरूपां स्त्रियं च अपि पुमांसं पुंश्चलीपतिं नदीम् उभयतः वाहां पञ्च अद्भुतं गृहं क्वचिद् हंसं चित्रकथं क्षौरपव्यं स्वयं भ्रमिं कथं स्वपितुः आदेशं विद्वांसः विपश्चितः अनुरूपम् अविज्ञाय अहो सर्गं करिष्यथ। श्रीशुक उवाच तन्निशम्य अथ हर्यश्वा औत्पत्तिकमनीषया वाचः कूटं तु देवर्षेः स्वयं विममृषुः धिया भूः क्षेत्रं जीवसंज्ञं यद् अनादि निजबन्धनम् अदृष्ट्वा तस्य निर्वाणं किम् असत्कर्मभिः भवेत् एक एव ईश्वरः तुर्यः भगवान् स्व आश्रयः परः तम् अदृष्ट्वा अभवं पुंसः
किम् असत्कर्मभिः भवेत् पुमान् न एव इति यद् गत्वा बिलस्वर्गं गतः यथा प्रत्यग्धामाविद इह किम् असत्कर्मभिः भवेत् नानारूपा आत्मनः बुद्धिः स्वैरिणी इव गुणान्विता तन्निष्ठां गतस्य इह किम् असत्कर्मभिः भवेत् तत्सङ्गभ्रंशित ऐश्वर्यं संसरन्तं कुभार्यवत् तद्गतिः अबुधस्य इह किम् असत्कर्मभिः भवेत् सृष्टि अप्ययकरीं मायां वेलाकूलान्तवेगितां मत्तस्य ताम् अविज्ञस्य किम् असत्कर्मभिः भवेत् पञ्चविंशतितत्त्वानां पुरुषः अद्भुतदर्पणम् अध्यात्मम् अबुधस्य इह किम् असत्कर्मभिः भवेत् ऐश्वरं शास्त्रम् उत्सृज्य बन्धमोक्ष अनुदर्शनं विविक्तपदम् अज्ञाय किम् असत्कर्मभिः भवेत् कालचक्रं भ्रमिः तीक्ष्णं सर्वं निष्कर्षयत् जगत् स्वतन्त्रम् अबुधस्य इह किम् असत्कर्मभिः भवेत् शास्त्रस्य पितुः आदेशं यो न वेद निवर्तकं कथं तद् अनुरूपाय गुणविश्रम्भी उपक्रमेत् इति व्यवसिता राजन् हर्यश्वा एकचेतसः प्रययुः तं परिक्रम्य पन्थानम् अनिवर्तनं स्वरब्रह्मणि निर्भात ऋषिकेश पदाम्बुजे अखण्डं चित्तम् आवेश्य लोकान् अनुचरन् मुनिः नाशं निशम्य पुत्राणां नारदात् शीलशालिनाम् अन्वतप्यत कः शोचन् सुप्रजः त्वं शुचां पदं स भूयः पाञ्चजन्यायाम् अजेन परिसान्त्वितः पुत्रान् अजनयद् दक्षः शबलाश्वान् सहस्रशः ते अपि पित्रा समादिष्टाः प्रजासर्गे धृतव्रताः नारायणसरः जग्मुः यत्र सिद्धाः स्वपूर्वजाः तद् उपस्पर्शनाद् एव विनिर्धूतमलाशयाः जपन्तः ब्रह्म परमं ते पुहूते अत्र महत्तपः अभक्षाः कतिचिन्मासान् कतिचित् वायुभोजनाः आराधयन् मन्त्रम् इमम् अभ्यस्यन्त इडस्पतिम् ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्ण्याय महाहंसाय धीमहि ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्ण्याय महाहंसाय धीमहि ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्ण्याय महाहंसाय धीमहि इति तान् अपि राजेन्द्र प्रतिसर्ग धियः मुनिः उपेत्य नारदः प्राह वाचः कूटानि पूर्ववत् दाक्षायणाः
संशृणुत गदतः निगमं मम अन्विच्छत अनुपदवीं भ्रातॄणां भ्रातृवत्सलाः भ्रातॄणां प्रायणं भ्राता यो अनुतिष्ठति धर्मवित् स पुण्यबन्धुः पुरुषः मरुद्भिः सह मोदते। एतावद् उक्त्वा प्रययौ नारदः अमोघदर्शनः। ते अपि च अन्वगमन् मार्गं भ्रातॄणाम् एव मारिषः। सध्रीचीनं प्रतीचीनं परस्य अनुपथं गताः। न अद्य अपि ते निवर्तन्ते पश्चिमा यामिनीः इव। एतस्मिन् काल उत्पातान् बहून् पश्यन् प्रजापतिः पूर्ववत् नारदकृतं पुत्रनाशम् उपाशृणोत्। चुक्रोध नारदाय असौ पुत्रशोकविमूर्च्छितः। देवर्षिम् उपलभ्य आह रोषात् विस्फुरित अधरः। दक्ष उवाच अहो असाधः साधूनां साधुलिङ्गेन नः त्वया असाधु अकार्य अर्भकाणां भिक्षोः मार्गः प्रदर्शितः। ऋणैः त्रिभिः अमुक्तानाम् अमीमांसितकर्मणां विद्यातः श्रेयसः पापलोकयोः उभयोः कृतः। एवं त्वं निरनुक्रोशः बालानां मतिभिः हरेः पार्षदमध्ये चरसि यशोः निरपत्रपः। ननु भागवता नित्यं भूत अनुग्रहकातराः ऋते त्वां सौहृदघ्नं वैरङ्करम् अवैरिणां नेत्थं पुंसां विरागः स्यात् त्वया केवलिना मृषा। मन्यसे यदि उपशमं स्नेहपाशनिकृन्तनं न अनुभूय न जानाति पुमान् विषयतीक्ष्णतां निर्विद्येत स्वयं तस्मान् न तथा भिन्नधीः परैः। यन्नः त्वं कर्मसन्धानां साधूनां गृहमेधिनां कृतवान् असि दुर्मर्षं विप्रियं तव मर्षितं तन्तु कृन्तन। यन्नस्त्वम् अभद्रम् अचरः पुनः तस्मान् लोकेषु ते मूढ न भवेद् भ्रमतः पदम्। श्रीशुक उवाच प्रतिजग्राह तद्बाढं नारदः साधुसम्मतः। एतावान् साधुवादः हि तितिक्षेत ईश्वरः स्वयम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारदशापो नाम पञ्चमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते षष्ठस्कन्धे पञ्चमोऽध्यायः। श्रीशुक उवाच
तस्यां स पाञ्चजन्यां वै विष्णुमायोपबृंहितः हर्यश्वसंज्ञानयुतं पुत्रानजनयद्विभुः अपृथग्धर्मशीलास्ते सर्वे दाक्षायणा नृप पित्रा प्रोक्ताः प्रजासर्गे प्रतीचीं प्रययुर्दिशम् तत्र नारायणसरस्तीर्थं सिन्धुसमुद्रयोः सङ्गमो यत्र सुमहन्मुनिसिद्धनिषेवितं तदुपस्पर्शनादेव विनिर्धूतमलाशयाः धर्मे पारमहंस्ये च प्रोत्पन्नमतयोऽप्युत तेऽपि रेतपये वोग्रं पित्रादेशेन यन्त्रिताः प्रजाविवृद्धये यत्तान् देवर्षिस्तान् ददर्शः उवाच चाथ हर्यश्वाः कथं स्रक्ष्यथ वै प्रजाः अदृष्ट्वान्तं भुवो यूयं बालिशा बतपालकाः तथैकपुरुषं राष्ट्रं बिलं चादृष्टनिर्गमं बहुरूपां स्त्रियं चापि पुमांसं पुंश्चलीपतिं नदीमुभयतो वाहां पञ्चाद्भुतं गृहं क्वचिद्धंसं चित्रकथं क्षौरपव्यं स्वयं भ्रमिं कथं स्वपितुरादेशम् अविद्वांसो विपश्चितः अनुरूपमविज्ञाय अहो सर्गं करिष्यथ श्रीशुक उवाच तन्निशं याथ हर्यश्व औत्पत्तिकमनीषया वाचकूटं तु देवर्षेः स्वयं विममृषुर्धिया भूः क्षेत्रं जीवसंज्ञं यदनादिनिजबन्धनम् अदृष्ट्वा तस्य निर्वाणं किमसत्कर्मभिर्भवेत् एक एवेश्वरस्तुर्यो भगवान् स्वाश्रयः परः तमदृष्ट्वा भवं पुंसः किमसत्कर्मभिर्भवेत् पुमान्नैवैति यद्गत्वा बिलस्वर्गं गतो यथा प्रत्यग्धामाविदयिह किमसत्कर्मभिर्भवेत् नानारूपात्मनो बुद्धिः स्वैरिणीव गुणान्विता तन्निष्ठामगतस्येह किमसत्कर्मभिर्भवेत् तत्सङ्गभ्रंशितैश्वर्यं संसरन्तं कुभार्यवत् तद्गतिरबुधस्येह किमसत्कर्मभिर्भवेत् सृष्टप्ययकरीं मायां वेलाकूलान्तवेगितां मत्तस्य तामविज्ञस्य किमसत्कर्मभिर्भवेत् पञ्चविंशतितत्त्वानां पुरुषोद्भुतदर्पणम् अध्यात्मबुधस्येह किमसत्कर्मभिर्भवेत् ऐश्वरं शास्त्रमुत्सृज्य बन्धमोक्षाणुदर्शनं विविक्तपदमज्ञाय किमसत्कर्मभिर्भवेत् कालचक्रं भ्रमिस्तीक्ष्णं सर्वं निष्कर्षयज्जगत् स्वतन्त्रमबुधस्येह किमसत्कर्मभिर्भवेत् शास्त्रस्य पितुरादेशं यो न वेद निवर्तकं कथं तदनुरूपाय गुणविश्रम्भ्युपक्रमेत् इति व्यवसिता राजन् हर्यश्वा एकचेतसः प्रययुस्तं परिक्रम्य पन्थानमनिवर्तनं स्वरब्रह्मणि निर्भात ऋषिकेशपदाम्बुजे अखण्डं चित्तमावेश्य लोकाननुचरन्मुनिः नाशं निशम्य पुत्राणां नारदाच्छीलशालिनाम् अन्वतप्यतकः शोचन् सुप्रजस्त्वं शुचां पदं
स भूयः पाञ्चजन्यायामजेन परिसान्त्वितः पुत्रानजनयद्दक्षः शबलाश्वान् सहस्रशः तेऽपि पित्रा समादिष्टाः प्रजासर्गे धृतव्रताः नारायणसरो जग्मुः यत्र सिद्धाः स्वपूर्वजाः तदुपस्पर्शनादेव विनिर्धूतमलाशयाः जपन्तो ब्रह्म परमं ते पुस्तेऽत्र महत्तपः अभक्षाः कतिचिन्मासान् कतिचिद्वायुभोजनाः आराधयन् मन्त्रमिमम् अभ्यस्यन्त इडस्पतिम् ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्ण्याय महाहंसाय धीमहि ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्ण्याय महाहंसाय धीमहि ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्ण्याय महाहंसाय धीमहि इति तानपि राजेन्द्र प्रतिसर्गधियो मुनिः उपेत्य नारदः प्राह वाचक्कूटानि पूर्ववत् दाक्षायणाः संशृणुत गदतो निगमं मम अन्विच्छतानुपदवीं भ्रातॄणां भ्रातृवत्सलाः भ्रातॄणां प्रायणं भ्राता योऽनुतिष्ठति धर्मवित् स पुण्यबन्धुः पुरुषो मरुद्भिः सह मोदते एतावदुक्त्वा प्रययौ नारदो मोघदर्शनः तेऽपि जान्वगमन्मार्गं भ्रातॄणामेव मारिष सध्रीचीनं प्रतीचीनं परस्यानुपथं गताः नाद्यापि ते निवर्तन्ते पश्चिमायामिनीरिव एतस्मिन् काल उत्पातान् बहून् पश्यन् प्रजापतिः पूर्ववन्नारदकृतं पुत्रनाशम् उपाशृणोत् चुक्रोध नारदायासौ पुत्रशोकविमूर्च्छितः देवर्षिम् उपलभ्याः रोषाद्विस्फुरिताधरः दक्ष उवाच अहो असाधो साधूनां साधुलिङ्गेन नस्त्वया असाध्वकार्यर्भकाणां भिक्षोर्मार्गः प्रदर्शितः ऋणैस्त्रिभिरमुक्तानाम् अमीमांसितकर्मणां विद्यातः श्रेयसः पाप लोकयोरुभयो कृतः एवं त्वं निरनुक्रोशो बालानां मतिबिद्धरेः पार्षदमध्ये चरसि यशोहानिरपत्रपः ननु भागवता नित्यं भूतानुग्रहकातराः ऋते त्वां सौहृदघ्नं वै वैरङ्करमवैरिणां नेत्थं पुंसां विरागः स्यात्त्वया केवलिनामृषा मन्यसे यद्युपशमं स्नेहपाशनिकृन्तनं नानुभूय न जानाति पुमान् विषयतीक्ष्णतां निर्विद्येत स्वयं तस्मान्न तथा भिन्नधीः परैः यन्नस्त्वं कर्मसन्धानां साधूनां गृहमेधिनां कृतवानसि दुर्मर्षं विप्रियं तव मर्षितं तन्तुकृन्तन यन्नस्त्वम् अभद्रमचरः पुनः तस्माल्लोकेषु ते मूढ न भवेद्भ्रमतः पदम् श्रीशुक उवाच प्रतिजग्राह तद्बाढं नारदः साधुसम्मतः एतावान् साधुवादो हि
तितिक्षेतेश्वरस्वयम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारदशापो नाम पञ्चमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।